అందరికీ నమస్కారములు. ఈరోజు సెషన్ వందే మాతరంతో స్టార్ట్ చేద్దాం. తర్వాత ప్రార్థన చేసుకుని మన కార్యక్రమంలో కొనసాగింపు చేద్దాం. गौतम जी वंदे मातरम गाएंगे. वंदे मातरम वंदे मातरम सुजलां सुफलां मलयज शीतलां शस्य श्यामलां मातरं वंदे मातरम. शुभ्रज्योत्स्ना पुलकितयामिनीं फुल्लकुसुमित द्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम् वंदे मातरम. వందే మాతరం. శారద గారు ప్రార్థన చేయండి. हरिः ओम गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्. ओम श्री महागणाधिपतये नमः. ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनाममित्रवतु. ओम श्री महासरस्वत्यै नमः. गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि. गुरु नमो गुरवे न गोरो परमं न शिशुरस्मि गुरोः मतिरस्मि गुरो मां पाहि गुरो. ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीव उपास्महे. श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं. शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः. ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः. असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय. ओम शांति शांति शांतिः. मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथिदेवो भव. ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ओम शांति शांति शांतिः. ధన్యవాదములండి. నమస్కారం. ఓకే, సెషన్ స్టార్ట్ చేస్తారా? HP రావు గారు. हरि ओम. क्या स्वागतं सर्वेभ्यः स्वागतं. क्षम्यताम्, अहं किञ्चित् व्यग्रः अस्मि. इदानीम् आरम्भं कुर्मः. एकं निमिषम्. आनन्दकुमारः अपि न आगतवान् स्यात्. हरि ओम्. प्रेवर्य अपि न आगतवान्. अहम् उपस्थितः. नमस्कारः महोदय. नमस्ते नमस्ते नमस्ते. तत् लिङ्क् स्थापयामि. एकनिमिषम्. किं लिङ्क् स्थापयति? चन्दमामा. अस्तु अस्तु. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात्
कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ऐ उणर्लुको ए ओं ऐ औ च हय वरट लण यमगण नम झभय गढ़ धश जबगढ़ दश खप चटत चटतव कपय शश सर हल इति माहेश्वराणि सूत्राणि। अस्माकं वेद संस्कृति समिति पक्षतः प्रति भानुवासरे संस्कृताभ्यासः प्रचलति। इदानीं तत्र चन्दामामा कथानुरोधेन भाषाभ्यासः व्याकरणाभ्यासः एतद्द्वयमपि चलति। तत्र चन्द्रशेखरमहोदयानां मार्गदर्शनं भाग्यवशात् वयं प्राप्तवन्तः। ते अत्यन्तम् उदारतया व्याकरणं सुलभं कृत्वा बोधयन्ति। अद्य ते उपस्थिताः सन्ति वा न जाने। अत्र नूतनाः तरुणाः युवकाः भवन्ति तर्हि सर्वेषाम् उत्साहः वर्धते। संस्कृतं श्रोतुं सर्वेषाम् इष्टं भवति। श्लोकरूपेण कथारूपेण पठितुं सर्वेषाम् इष्टं भवति। संस्कृतभाषणं न इच्छन्ति, न कुर्वन्ति। जानन्ति किन्तु संकोचवशात् भयकारणेन संस्कृतभाषणे अग्रे न आगच्छन्ति। तथा न भवेत्। प्रत्येकः अपि सदस्यः संस्कृतभाषणं संवादः कथनं कुर्यात्, स्व अभिप्रायं वदेत्, प्रश्नान् पृच्छेत्। तदर्थमेषः अवकाशः। यावत् चन्दमामा पुरतः नागच्छति तावत् कृपया एकः वाक्यपञ्चकं वाक्यत्रयं संस्कृतं वदतु इति अहं निवेदयामि। धन्यवादः। महोदय, चन्दमामा सिद्धः अस्ति वा? अस्ति अस्ति आगच्छति एकं निमिषम्। चन्दमामा पुरतः नास्ति इति अहं वदामि तावदेव। आगच्छति एकं निमिषम्। अत्र भगिन्यः मातरः एव अधिकाः दृश्यन्ते। अर्चना, ज्ञानेश्वरी, अनन्तलक्ष्मी, स्वाति, शारदा,
वसुंधरा, लक्ष्मी, माधवी, तदस्य सत्यप्रसादः, श्रीनिवासाचार्यः, मुरलीकृष्णः। गुरुजी, हाँ मम समीपे हस्तना सप्ताह का चंदमामा पत्रिका लब्धुं तर्हि दर्शयतु दर्शयतु। साधितवान् द्रष्टुं शक्नोति वा? हाँ, इदानीम् आगतम्। अस्तु, सर्वेभ्यः नमस्कारः। आगतं महोदय। आगतम्। अत्र चतुर्थपरिच्छेदः आरम्भं कर्तुम् आवश्यकम्। एकदा रमणः इतः वा? अतः एकदा रमणः धनगुप्तस्य गृहं गत्वा उक्तवान्, भवान् मां वञ्चकं मन्यते, किन्तु ग्रामीणाः सर्वे मां प्रशंसन्ति। ग्रामे सामान्यजनाः अपि कुटीरनिर्माणार्थं धनं दत्तवन्तः। भवान् एकः एव एकं नाणकम् अपि न दत्तवान्। अत्र कोऽपि चत्वारि वाक्यानि। पठन्तु। एकवारं अन्यजना कोऽपि पठितुं सम्यक् अस्ति खलु महोदय? ओम ओम ओम। कोऽपि पठन्तु। शारदा माता। महोदय, रमणः धनगुप्तस्य गृहं गत्वा उक्तवान्, भवान् मां वञ्चकं मन्यते, किन्तु ग्रामीणाः सर्वे मां प्रशंसन्ति। ग्रामे सामान्यजनाः प्रशंसन्ति। ग्रामे सामान्यजनाः अपि कुटीरनिर्माणार्थं धनं दत्तवन्तः। भवान् एकः एवं एव एकं नाणकम् अपि न दत्तवान्। भवान् एकः एव मिलित्वा पठितुम् आवश्यकम्। एकः एव एकं नाणकम् अपि न दत्तवान्। अत्र स्थापयतु। इदानीं किञ्चित् अवगाहनमस्ति वा? किमस्ति कथा? किमस्ति अत्र? एकदा वदतु। स्वीयवाक्येन वक्तुं शक्नोति वा? आं महोदय। वदतु। धनगुप्तः धनिकस्य रमणः धनिकः धनगुप्तस्य गृहं गतवान् च उक्तवान्, भवान् अहं मां वञ्चकः त्वं मन्यते, किन्तु ग्रामीणाः त्वं मन्यसे। किन्तु ग्रामीणाः सादृशः न, ते सर्वे मां प्रशंसन्ति। अहं न वञ्चकः अस्मि। ग्रामे सर्वे जनाः कुटीरनिर्माणार्थं धनं दत्तवान्, किन्तु त्वम् एकः रूप्यकम् अपि न दत्तवान् इति। अस्तु, सम्यक् उक्तवती। पुनः कोऽपि वक्तुं शक्नोति वा? श्रीनिवासाचार्य महोदय, डॉक्टर श्रीनिवासाचार्य महोदय, एतत् परिच्छेदस्य विवरणं ददातु। धनगुप्तः कोपेन रमणं प्रति उक्तवान्, ऋणार्थं बहवः जनाः अत्र आगच्छन्ति। मम सकाशतः ऋणं स्वीकृत्य मम प्रशंसां कृत्वा ते गच्छन्ति। मयि यावत्कालं धनं भवति तावत्कालं जनाः प्रशंसन्ति एव। मयि यावत्कालं धनं भवति तावत्कालं जनाः प्रशंसन्ति एव। भवादृशाः निर्गतिकाः धनिकैः दत्तं धनं स्वगृहं दरिद्राणां कृते दत्वा महान् धनिकैः दत्तं धनं संगृह्य
संगृह्य धनिकैः दत्तं धनं संगृह्य संगृह्य ग्रह्य का द- ग्रह्य नहीं गृह्य संगृह्य दरिद्राणां कृते दत्वा महान् परोपकारी इति कीर्तिं सम्पादयन्ति। मादृशस्य धनिकस्य कृते एतादृशी कीर्तिः मास्तु इति अवमानं कृत्वा रमणं अपमानं प्रेषि अपमानं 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 अवमान अवमानम् अपमानं अपमानम् इति अवमान अत्र अवमानमस्ति अवमानमस्ति महोदय। इति अवमानं कृत्वा रमणं प्रेषितवान्। धनगुप्तः शक्नोति वा भवान्? महोदय भवान् स्वीयवाक्येन विवरणं दातुं शक्नोति वा? प्रयत्नं करोमि महोदय, प्रयत्नं कुर्मः। धनगुप्तः कोपेन रमणं प्रति उक्तवान्, ऋणार्थं बहवः जनाः अत्र आगच्छन्ति। धनगुप्तः कोपेन रमणं प्रति उक्तवान्। धनगुप्तः उक्तवान्। कथम् उक्तवान्? धनगुप्तः उक्तवान्। धनगुप्तः कोपेन उक्तवान्। धनगुप्तः उक्तवान्। कथम् उक्तवान्? कोपेन उक्तवान्। केन प्रति उक्तवान्? रमणं प्रति। कं प्रति उक्तवान्। अस्तु, किम् उक्तवान्? ऋणार्थं बहवः जनाः अत्र आगच्छन्ति। ऋणार्थं किमर्थम् आगच्छन्ति? बहवः जनाः ऋणार्थम् आगच्छन्ति। अत्र क्रियापदं किमस्ति? अत्र क्रियापदं किमस्ति? आगच्छन्ति। आगच्छन्ति। क्रियापदम् आगच्छन्ति। के आगच्छन्ति? जनाः आगच्छन्ति। कुत्र आगच्छन्ति? अत्र आगच्छन्ति। किमर्थम् आगच्छन्ति? ऋणार्थम् आगच्छन्ति। जनाः कति जनाः सन्ति? बहवः जनाः सन्ति। बहवः जनाः अत्र ऋणार्थम् आगच्छन्ति। अस्तु, मम सकाशतः ऋणं स्वीकृत्य मम प्रशंसां कृत्वा ते गच्छन्ति। कः के गच्छन्ति? ते जनाः गच्छन्ति। बहवः जनाः, ये जनाः आगच्छन्ति ते गच्छन्ति। ये जनाः आगच्छन्ति ते गच्छन्ति। किं कृत्वा गच्छन्ति? प्रशंसां कृत्वा गच्छन्ति। ऋणं स्वीकृत्य प्रशंसां कृत्वा ते जनाः गच्छन्ति। एकं कार्यं ऋणं स्वीकृत्य, द्वितीय कार्यं मम प्रशंसां कृत्वा द्वे कार्यं कुर्वन्ति। द्वे कार्ये कुर्वन्ति खलु? द्वे कार्ये कुरुतः। द्वे कार्ये कुरुतः। प्रथमकार्यं किमस्ति? ऋणं स्वीकुर्वन्ति। ऋणं स्वीकृत्य द्वितीयकार्यं मम प्रशंसां कृत्वा। द्वितीयकार्यं किमस्ति? प्रशंसां कृत्वा मम प्रशंसां कुर्वन्ति। मयि यावत्कालं धनं भवति तावत्कालं जनाः प्रशंसन्ति एव। मम सकाशे यावत्कालं धनं भविष्यति तावत्कालं जनाः प्रशंसन्ति। यदि धनं नास्ति किं करोति? न प्रशंसन्ति, प्रशंसां न कुर्वन्ति खलु? तो मयि तृतीया विभक्ति। अहं शब्दस्य तृतीया विभक्ति मयि। मयि यत्कालं सप्तमी विभक्ति। मया दत्तं। वदतु महोदय। मयि यावत्कालं धनं भवति तावत्कालं जनाः प्रशंसन्ति एव। मम धनगुप्तस्य सकाशे धनम् अस्ति, अतः जनाः प्रशंसन्ति। धनगुप्तः
धनं प्रयच्छति ऋणरूपेण अतः जनाः प्रशंसन्ति। यदि धनगुप्तः धनं न यच्छति तर्हि जनाः न प्रशंसन्ति। किंच धनगुप्तः ऋणरूपेण धनं प्रयच्छति न तु साहाय्यरूपेण। अग्रे सः वदति भवादृशाः निर्गतिकाः। भवादृशाः निर्गतिकाः धनिकैः दत्तं धनं संगृह्य दरिद्राणां कृते दत्वा महान् परोपकारी इति कीर्तिं सम्पादयन्ति। निर्गतिकाः अर्थात् निर्गतिकाः वदति अत्र वक्ता कः? धनगुप्तः। धनगुप्तः कं प्रति वदति? रमणं प्रति वदति। रमणः धनगुप्तस्य गृहम् आगतवान् खलु। तदा धनगुप्तः रमणेन सह सम्भाषणं करोति, स्ववृत्तान्तं निवेदयति। तत्र आरम्भे वयं पश्यामः धनगुप्तः कोपेन। कोपहेतुः कः? कोपस्य कारणं किम्? तर्हि पूर्वं रमणः धनगुप्तस्य गृहं गत्वा धनगुप्तं वदति, अरे धनगुप्त, सामान्याः अपि धनं यच्छन्ति, किन्तु भवान् एकः एव तादृशः यः एकमपि नाणकं न प्रयच्छति, कथमेतदिति निन्दति। रमणः धनगुप्तस्य गृहं गत्वा धनगुप्तं निन्दति। तेन धनगुप्तः कोपाविष्टः, कुपितः, कोपेन रमणं प्रति वदति, अरे कथं माम् एवं निन्दति? मम गृहे तु ऋणार्थं बहवः आगच्छन्ति, मम सकाशतः ऋणं स्वीकुर्वन्ति, मम प्रशंसां कुर्वन्ति। यावत् कालं मम धनं भवति तावत् कालं जनाः प्रशंसन्ति एव। किंच भवादृशाः त्वादृशाः निर्गतिकाः, येषां सकाशे धनं नास्ति, कार्यं नास्ति, किमपि सामर्थ्यं नास्ति, ते किं कुर्वन्ति? धनिकानां गृहेषु गत्वा निर्गतिकाः अर्थात् किमस्ति? येषां गतिः नास्ति। येषां गतिः नास्ति ते निर्गतिकाः। किमपि धनं नास्ति, किमपि नास्ति, ते किं कुर्वन्ति? अन्य धनं स्वीकृत्य निर्गतिकाः अस्ति। ते धनिकैः दत्तं धनं संगृह्य धनिकानां गृहेषु गत्वा ततः धनं याचित्वा गृह्णन्ति, धनसंग्रहणं कुर्वन्ति, दरिद्रेभ्यः प्रयच्छन्ति। तेन दरिद्राः किं वदन्ति? ओहो, एषः महान् उपकारी। किंच उपकारी अत्र रमणः नास्ति, उपकारी अत्र धनिकः अस्ति इति धनगुप्तस्य कथनतात्पर्यः, विचारः। तो धनिकः धनं दत्तवान् खलु। वस्तुतः धनिकः। क्षम्यतां महोदय, अत्र रमणः धनिकस्य गृहं गतवान् वा? पूर्वमेव अस्ति खलु, पूर्वभागे उक्तवान् खलु, धनगुप्तस्य जायमानः अस्ति खलु। सप्त अत्र पश्यतु, अत्र एकदा रमणः धनगुप्तस्य गृहं गत्वा उक्तवान्। एषः प्रसङ्गः धनगुप्तस्य गृहे एव। तत्र पूर्वं रमणम् आहूय धनगुप्तः भाष्यं कृतवान् खलु। न, रमणः नाहूय, एकदा अत्र पश्यतु, चतुर्थ परिच्छेदे पश्यतु, द्वितीय पेरा महोदय। अस्तु अस्तु, सः अन्यः विषयः, इदानीं नूतनः विषयः। आम् आम् आम्।
एकदा अत्र पश्यतु सत्यवान् आम् महोदय, आम् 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 महोदय, आम् महोदय। ततः एकदा रमणः यथा धनगुप्तस्य कथञ्चित् प्रतिकारः करणीयः एव इति तस्य सङ्कल्पः। आम् अपमानितः धनगुप्तेन अपमानितः रमणः आम् पुनः कदाचित् धनगुप्तस्य गृहं गत्वा एवं वदति। आम् आम् किं वदति? ग्रामेण सर्वे मां प्रशंसन्ति। सत्यवान् अरे महोदय, धनगुप्ता, आम् सत्यवान् महोदय, महोदय, आम् महोदय, एतत् परिच्छेदः पठतु। आम् महोदय। एकदा रमणः धनगुप्तस्य गृहं गत्वा उक्तवान्, भवान् मां वञ्चकं मन्यते, किन्तु ग्रामीणाः सर्वे मां प्रशंसन्ति। ग्रामे सामान्यजनाः अपि कुटीरनिर्माणार्थं धनं दत्तवन्तः। भवान् एकः एव एकं नाणकमपि न दत्तवान्। क्षम्यतां महोदय, अहं किञ्चित् मिस् कृतवान्। क्षम्यतां क्षम्यताम्। अस्तु, इदानीम् अवगतं खलु? आम् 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 महोदय, आम् अहम् अनुसृतवान्। किम् अवगतम् अभवत्? प्रथमं धनगुप्तः रमणम् आहूतवान्, निन्दितवान्। अनन्तरं धनगुप्तस्य गृहं रमणः गतवान्। एवं द्विवारं सम्भाषणम् अभवत् तत्र। ओम् किं सम्भाषणम् अभवत्? प्रथमं रमणं धनगुप्तः निन्दितवान्। अनन्तरं धनगुप्तस्य गृहं गत्वा रमणः उक्तवान्, अहं भवान् माम् अन्य चिन्तयति वञ्चकम् इत्युक्ते अहं वञ्चकः नास्ति, किन्तु ग्रामीणाः कृते एव ग्रामीणां कृते एव अहं कार्यं करोमि इति। ग्रामीणाः सर्वे मां प्रशंसन्ति। ते भवान् एकमेव किमपि न दत्तवान् इति, एकं नाणकमपि न दत्तवान्। किमर्थं न दत्तवान्? भवान् सम्यक् नास्ति इति निन्दितवान्। किं कृतवान्? निन्दितवान्। न निन्दितवान् नास्ति, अत्र अहं सत्यम् उक्तवान्। सः सत्यम् उक्तवान्। भवान् एकः एव एकं नाणकमपि न दत्तवान् इति किञ्चित् निन्दारोपणं कृतवान् खलु? सत्यमेव उक्तवान्। सर्वे दास्यन्ति, भवान् एव न ददाति। आम्, तत्कारणात् किञ्चित् निन्दावाक्यं दत्तवान् खलु? भवान् न ददाति इति उक्तवान्। धनगुप्तः अपि जानाति अहमेव न दत्तवान् इति। परन्तु न दत्तम् इति निन्दा कृतवान् खलु? एकं निन्दा एव, सत्यमेव उक्तवान्। एका निन्दा। सत्यमेव उक्तवान्, परन्तु निन्दारोपणं कृतवान्। सर्वे ददति, भवान् न ददाति आम् महोदय इति निन्दा। आम् महोदय। अस्तु महोदय, धन्यवादाः। राजलक्ष्मी माता, राजलक्ष्मी। आं महोदय, नमस्ते। भवती अग्रे पठतु। अत्र निर्गतिकानां कृते तेन धनेन कुटीरान् निर्माय दत्तवान् इति, ततः पठतु। रमणः गृहं गतम् अटित्वा, अत्र न महोदय? निर्गतिकाः धनिकैः दत्तं धनं संगृह्य दरिद्राणां कृते तत्र पठतु। भवादृशाः निर्गतिकाः धनिकैः दत्तं धनं संगृह्य दरिद्राणां कृते दत्वा महान् परोपकारी इति कीर्तिं सम्पादयन्ति। मादृशस्य धनिकस्य कृते एतादृशी कीर्तिः मास्तु इति अवमानं कृत्वा रमणं प्रेषितवान्। अवगतं किमस्ति? वदतु। अत्र किम् अभवत्? अत्र धनगुप्तः रमणं प्रति ये सम्भाषणं कृतवान्। रमणः धनं संगृह्य ग्रामीणे गृहं निर्मापयति खलु। एतत् विषये रमणं महान् परोपकारी अत्र भवादृशाः निर्गतिकाः किम् उक्तवान्? धनगुप्तः किम् उक्तवान्? भवादृशाः निर्गतिकाः
धनिक रमण भवादृशः अर्थं कीदृशाः रमणदृशाः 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 निर्गतिकाः किं कुर्वन्ति धनिकैः दत्तं धनं संगृह्य धनिकैः दत्तं केन दत्तं धनिकैः सह कैः दत्तं कैः दत्तं धनिकैः धनिकैः दत्तं धनवन्तः समीपे स्वीयधनं नास्ति रमणस्य स्वीयधनं नास्ति धनिकैः दत्तं स्वीकृत्य संगृह्य किं कुर्वन्ति दरिद्राणां कृते ददति गृहं निर्मापयति गृहं निर्माणयति पर धनं केन कैः धनमस्ति धनिकैः धनिकैः धनवन्तैः धनिकैः धनमस्ति धनं केषामस्ति धनं धनिकानामस्ति केषामस्ति धनिकानामस्ति केषां धनमस्ति धनिकानां धनं संगृह्णाति गृहं निर्माणं करोति परन्तु धनं केन दत्तं कैः दत्तं धनिकैः दत्तं नामं कैः मिलितं रमणः रमणः केन मिलितं रमणेन मिलितं महान् परोपकारी इति नाम रमणेन मिलितं सम्पादयति रमणः सम्पादयति परन्तु धनं तस्य धनं नास्ति खलु रमणस्य धनं नास्ति धनिकस्य धनमस्ति धनिकानां धनमस्ति महोदय रमणस्य कीर्तिः धनगुप्तस्य धनं काप्रे महोदय वदतु नमो अकः भोः नमो नमः अकल महोदय नमो अकः भवतः नमो नमः महोदय अत्र एकवारम् अवधानं ददतु काप्रे महोदय वदतु ऋणार्थं बहवः जनाः अत्र आगच्छन्ति अत्र इत्यस्य कः अर्थः भोः सः धनगुप्तः वदति मम गृहमिति तदेव नाम अत्र सप्तमी किल अत्र इति सप्तमी किल भोः अत्र आगच्छन्ति इत्यस्य कम् अर्थं वक्तुम् इच्छामः मम गृहम् इत्य सप्तमी न भवति किल भोः अत्र इत्य सप्तमी किल अत्र प्रयुक्त अत्र शब्देन सप्तमी स्वीकर्तव्या किल अतः यथा कथञ्चित् वदन्ति ते तदेव स्वीकर्तव्यमेव अत्र इति तु सप्तमी न युज्यते किल काप्रे महोदय जनाः अत्र नम तेलुगु संप्रदाय ప్రభావः प्रायः इति मन्ये अहम् इక్కడికి వస్తూ ఉంటారు इति वदामः తెలుగు మధ్య నా దగ్గరికి వస్తారు इति जनाः मद्गृहम् आगच्छन्ति स्म अथवा मम समीपम् आगच्छन्तः स्मिति साधु वा इति चिन्तयन्तु कृपया काप्रे महोदय हरि ओम् हरि ओम् अपि च एकदा इत्यस्य कः अर्थः भोः एकदा धनगुप्तः वा किं वा अन्ते प्रायः अन्तिम पङ्क्तौ वा कुत्रापि अस्ति एकदा सः मम गृहं किमपि आगतवान् एकदा इत्यस्य को वा अर्थः स्यात् भोः कदाचित् इति अर्थः लभ्यते वा एकदा इत्यस्य एकदा अर्थात् कदाचित् अर्थः కాదండి ఏకదా అంటే ఒకసారి అంటే ఏకదా అంటే సకృతి చేత కల భోः కాప్రే మहोदय ఏకదా ఇత్యస్య సకృత్ సహ పీతవాన్ జలం ఏకదా సహ జలం పీతవాన్ ఏకదా సహ ఏకదా నామ ఏకవారమేవ గతవాన్ ఇత్యర్థः किल भोः परं सः अर्थः अत्र न अभिप्रेतः किल कदाचित् सः गतवान् इति किल भोः कदाचित् रमणः गतवान् इति कदाचित् गतवान् अथवा कस्मिंश्चित् दिने गतवान् इत्यर्थे कदाचित् गतवान् इति प्रयोक्तुं शक्नुमः कस्मिन् दिने एकवारं रमणः गतवान् आमामां तदेव महोदय आमां कथालेखकः
भावं प्रकाशयति न तु व्याकरण सूक्ष्मांशान्। ये व्याकरणं जानन्ति ते कथां न लिखन्ति, ये कथां लिखन्ति ते व्याकरणं न जानन्ति। नाम एतत् व्याकरणविषयः नास्ति खलु भोः, सामान्यविषयः खलु। एकदा इत्यस्य सर्वदा एकदा सदा इति को अर्थः? अस्तु अस्तु, सामान्यविषयः। भवन्तः यदि यथा इच्छन् तथा, नाम आकलमहोदयः व्याकरणद्वारा कथां वा पाठं वा किमपि वदन्ति इति कृत्वा अहं साहसं कृतवान्। मम उद्देशोऽपि व्याकरणमिति अस्ति। मम उद्देशोऽपि कथमपि व्याकरणविषयः अत्र कोऽपि नास्ति भोः। व्याकरणमिति भीतिं न जनयन्तु, व्याकरणमिति किमपि नास्ति। एकदा इत्यस्य कः अर्थः? कदाचित् अस्तु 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 सत्यप्रसाद महोदय एकवारं पुनः अग्रे तात्पर्यम्। इदानीं किं कुर्मः, किञ्चित् अवकाशं ददामः। तावत् ग्राह्यम्। नमस्कार महोदय। ददामः इति भवति सत्यप्रसाद महोदय किमपि नैव वदामि। ददामः इति भवति वा दद्मः इति भवति वा? व्याकरण अत्रापि व्याकरणस्य विशेषः नाङ्गीकुर्वन्ति इति मन्ये प्रायः। भवतु अस्तु ददामः इति न भवतु भोः, दद्मः भवतु पदविषये न वाक्यविषयेपि तथा भवतु। अस्तु, शुभं भोः, शुभं भोः, धन्यवादः। अपि च एतदपेक्षया वदतु महोदय। पञ्चतन्त्रकथाः पठतु इति। पञ्चतन्त्रकथाः दृश्यते खलु अत्र? भवादृशाः निर्गतिकाः धनैः दत्तं धनं संगृह्य दरिद्राणां कृते दत्त्वा महान् परोपकारी इति कीर्तिं सम्पादयति। कः पठति? सत्यप्रसाद महोदय, मुरलीकृष्ण महोदय। यस सर। मादृशस्य धनिकस्य कृते एतादृशी कीर्तिः मास्तु इति अवमानं कृत्वा रमणं प्रेषितवान्। मादृशस्य धनिकस्य कः? कस्य? मादृशस्य। मादृशस्य अर्थात् कः? धनगुप्तः अस्ति। धनगुप्तः मादृशः वदति। धनिकस्य कृते मा कृते मया अर्थात् मम कृते एतादृशी कीर्तिः मास्तु। मम कृते एतादृशी कीर्तिः मास्तु, न आवश्यकं। मास्तु अर्थात् किमस्ति? महा अस्तु। न आवश्यकं मां न आवश्यकं, मां किमपि कीर्तिः न आवश्यकं। तथैव कीर्तिः न आवश्यकं। तत्कारणात् अहं धनं न दत्तवान्। धनं न दत्तवान् इति उक्तवान्। इति कः उक्तवान्? इति धनगुप्तः उक्तवान्। अपितः केन प्रति उक्तवान्? रमणं प्रति उक्तवान्। रमणं प्रति कं प्रति उक्तवान्? कं प्रति उक्तवान्? रमणं प्रति उक्तवान्। इति अवमानम् अभवत्। रमणस्य अवमानम् अभवत्। किमर्थम् अवमानम् अभवत्? रमणः परोपकारी इति नास्ति इति उक्तवान् खलु। भवान् परोपकारी नास्ति। यः धनं दत्तवान् सः परोपकारी अस्ति। भवान् विना किमपि धनं दत्वा परोपकारी नामं स्वीकरोति इति निन्दा कृतवान् खलु। आम् ऋणं कृत्वा धनगुप्तस्य कीर्तिवन्तः अभवत्। धनं न दत्तवान्, परन्तु अन्येन धनेन ऋणं दत्तवान्। नाम कीर्ति कः प्राप्तवान्? रमणः प्राप्तवान्। रमणार्थं कस्य धनमस्ति? धनिकैः धनमस्ति। धनिकस्य धनमस्ति। कीर्ति रमणः प्राप्तवान्।
तो तथैव भवान् किमपि न करोति इति निन्दा कृतवान् रमणं रमणं निन्दा कृतवान् अपमानं कृतवान् అవమానం कृतवान् కృత్వా అవమానం इति अवमानं कृतवान् तदनन्तरं किम् अभवत् इति पठतु रमणः रमणः अतीव कुपितः दुःखितः च अभवत् अभवत् आ, रमणः अतीव कुपितः कुपितः दुःखितः दुःखितः अभवत् कः अभवत् कुपितः रमणः अभवत् रमणः अभवत् Yes. किम् अभवत् कुपितः दुःखितः च कुपितः दुःखितः च अभवत् अभवत् तदनन्तरं पठतु प्रवृत्तं सर्वं वृत्तान्तं श्रुत्वा रमणस्य पिता उक्तवान् रमणस्य पिता उक्तवान् वत्स धनगुप्तः सदा बहुगर्ह्यं वदति ओहो डीपर मीनिंग ओहो अन्यान् निन्दति च सार्वजनिक कार्यार्थं प्रवृत्ताः प्रशंसया संतुष्टाः निन्दया खिन्नाः च न भवन्ति अतः धनगुप्तस्य विषये मा चिन्तयतु। अत्र अर्थं किमस्ति पिता उक्तवान् सार्वजनिक सेवाकार्यार्थं सदा प्रशंसया संतुष्टाः निन्दया खिन्नाः च न भवति। नन्दा भी भविष्यति प्रशंसा भी भविष्यति प्रशंसया न भविष्यति संतुष्टा न भविष्यति तो परोपकारी इति नामम् आवश्यकं चेत् तथैव कुपितः न भवतु सन्तुष्टः भवतु तो परोपकारी कः भवति यदा कार्यं करोति परन्तु कीर्ति कृते न चिन्तयेत् सः एव सम्यक् परोपकारी भवति खलु यदि कीर्ति करोति चेत् सन्तुष्टः यदि अपमानं करोति चेत् दुःखितः इति मा भवतु इति कः उक्तवान् मा चिन्तयेत् रमणस्य पिता अस्ति रमणस्य पिता उक्तवान् तो इति सम्यक् खलु परोपकारी अर्थात् किमस्ति किमपि फलितं न चिन्तयति कार्यमेव करोति तथैव सम्यक् कार्यमेव करोति परन्तु तस्य फलितस्य कीर्ति न चिन्तयति अस्तु अग्रे गच्छामः पितुः महोदय पितुः वदतु पितुः उपदेश अग्रे अन्य अर्चना महोदय अर्चना जी अस्तु न पठति अर्चना न आगच्छति अनन्तलक्ष्मी जी आं महोदय नमो नमः। नमो नमः। पितुः उपदेशेन रमणस्य कोपः न शान्तः। सः मित्राणां समीपे स्वीयम् अपमानं निवेदितवान्। ते अपि उक्तवन्तः धनगुप्तस्य वचनमात्रेण भवान् वञ्चकः मूर्खः वा न भवति। तादृशानि वचनानि श्रवणसमनानन्तरम् एव विस्मरणीयानि इति। पितः किम् उक्तवान्? पितः एतादृशवाक्यं न मनसि अतः धनगुप्तस्य विषये मा चिन्तयतु तथैव मित्राणामपि मित्राणि परन्तु रमणस्य कोपः न शान्तः। अतः
सः मित्रेण सह सम्भाषणं कृतवान् मित्रेण सह सम्भाषणं कृतवान् मित्रेण सह सम्भाषणं कृतवान् तस्य अवमानं तेन सह मित्राणि अपि उक्तवन्तः धनगुप्तस्य वचनमात्रेण भवान् वञ्चकः मूर्खः वा न भवति तादृशानि वचनानि एककर्णेन श्रुत्वा एककर्णेन विसृजनीयानि इति उक्तवन्तः मित्राणि उक्तवन्तः अस्तु अग्रे पठति पद्मजाजी रमण सकाशतः महोदय अपन पठामि वा महोदय पद्मजा महोदय पठतु रमणसकाशतः उपकृताः अपि तं प्रति एवम् उक्तवन्तः भवान् देवसदृशः मानवः अतः एव भत्सनानि श्रुत्वापि अस्माकं कृते उपकारं करोति इति एवं सर्वे रमणं प्रशंसितवन्तः एव न तु धनगुप्तस्य प्रवृत्तिं खण्डितवन्तः पुनः वदतु पुनः पठतु रमणसकाशतः उपकृताः अपि तं प्रति एवम् उक्तवन्तः भवान् देवसदृशः मानवः अतः एव भत्सनानि श्रुत्वापि अस्माकं कृते उपकारं करोति इति एवं सर्वे रमणं प्रशंसितवन्तः एव न तु धनगुप्तस्य प्रवृत्तिं खण्डितवन्तः किं कृतवन्तः ते रमणं प्रशंसितवन्तः एव धनगुप्तं न खण्डितवन्तः तस्य प्रवृत्तिं धनगुप्तं न खण्डितवन्तः धनगुप्तं निन्दा न कृतवन्तः ते किं कृतवन्तः रमणं प्रशंसितवन्तः भवान् सम्यक् कार्यं करोति भवान् बहु उपकारं करोति भवान् देवसदृशः अस्ति मानवः नास्ति साक्षात् देवः अस्ति तो भवान् आगत्य अस्माकं कृते बहु उपकारं कृतवान् भत्सनानि श्रुत्वापि इतनी वाचनानि श्रुत्वा तस्य प्रशंसां पुनः कृतवन्तः परन्तु धनगुप्तं न निन्दितवन्तः न खण्डितवन्तः धनगुप्तः सम्यक् न उक्तवान् इति न उक्तवन्तः इति रमणस्य कृते किम् अभवत् किञ्चित् चिन्ता अभवत् रमणः इदानीमपि शान्तः न अभवत् पुनः एकवारं परिच्छेदः पठतु रमणसकाशतः उपकृताः अपि तं प्रति एवम् उक्तवन्तः भवान् देवसदृशः मानवः उपकृताः अर्थात् किमस्ति ते सहकारं स्वीकृतवन्तः रमणस्य ये ग्रामीणाः उपकारं स्वीकृतवन्तः ये ग्रामीणाः उपकारं स्वीकृतवन्तः ते उपकृताः ते किं कृतवन्तः ते उक्तवन्तः ते किं कृतवन्तः रमणं प्रति एवम् उक्तवन्तः किम् उक्तवन्तः भवान् उत्तमः मानवः इति निन्दानि श्रुत्वा अपि उपकारं करोति एव पत्राणि श्रुत्वा निन्दां श्रुत्वा कार्यं करोति उपकारं करोति
तत्कारणात् भवान् देवसदृशः अस्ति। भवान् देवसदृशः अर्थात् साक्षात् देवः एव देवसदृशः तासां अस्ति तु इति देवसदृशः एव। प्रशंसां कृतवन्तः, पुनः प्रशंसां कृतवन्तः, परन्तु धनगुप्तस्य निन्दा न कृतवन्तः। धनगुप्तस्य सम्यक् नास्ति, धनं न दत्तवान्, सम्यक् मानवः नास्ति इति न तथैव निन्दा न कृतवन्तः ते, खलु? आं महोदय। परन्तु रमणं किं चिन्तयति, तं निन्दां कर्तुम् आवश्यकम् इति चिन्तयति। प्रतीकारं कर्तुम् आवश्यकम्। आवश्यकं धनगुप्तं नन्दां कर्तुम् आवश्यकम् इति चिन्तयति। तथैव प्रायशः परोपकारी तथैव न चिन्तनं सम्यक् नास्ति, खलु? महोदय। प्रायशः सर्वे अपि धनिकात् भीताः सन्ति। धनिकाः भीताः अपि सन्ति, तथैव अपि अस्ति। महोदय, महोदय पूर्वम् एक पदम् अहं सम्यक् न ज्ञातवती, एकवारं वदतु। कुत्र अस्ति? नाट् इन् दिस् पेराग्राफ्। कुत्र अस्ति? कुत्र? एतत् अंशं पूर्वपरिच्छेदे परिच्छेद श्रवणसमनन्तरं पितुः अत्र विन्न वेण्टने, इस् दट् द वर्ड्? श्रवणानन्तरं श्रवणसमनन्तरम् इट् इस् गिवन्। श्रवणसमयानन्तरं मित्राणि सह दत्त तत्र अस्ति महोदय। मित्राणि उक्तवन्तः। तादृशानि वचनानि श्रवणसमनन्तरम् एव विस्मरणीयानि इति। श्रवणसमयानन्तरं तदेव श्रवणानन्तरं स्वीकरोतु। कुत्र वदति भवती? रमणसकाशतः उपकृताः अस्ति खलु, तस्य पूर्वं तस्मात् श्रवणसमनन्तरं तादृशानि गुरु महोदय श्रवणसमनन्तरम् एव विस्मरणीय। श्रवणसमनन्तरम् अर्थात् విన్న వెంటనే మర్చిపోవాలి అని చెప్పారు. श्रवणसमनन्तरं सम्यक् अस्ति वा महोदय? गुरुजीं पृच्छामः। महोदय चन्द्रशेखर महोदय कोऽपि श्रवणसमनन्तरं किञ्चित् विवरणं करोतु महोदय। सा सम्यगेव उक्तवती, श्रवणसमनन्तरं विनवेण्टने, अदे अर्थः। तस्य प्रयोगं कथमस्ति? श्रवणसमयानन्तरं नास्ति वा? समनन्तरं किमस्ति? समयः इति समयस्य अत्र अवकाशः एव नास्ति। सम उपसर्गः अनन्तरं, श्रवणस्य अनन्तरं, समनन्तरं तत् प्रयोगम् अहम् आगतं नास्ति महोदय। कथं प्रयोगमस्ति तत् प्रयोगं मां सम्यक् अवगतं नास्ति। एवं प्रयोगः भवति, श्रवणसमनन्तरम्। चन्द्रशेखर महोदय किञ्चित् विवरणं दातुं शक्नोति वा महोदय? एतत् प्रयोगं किमस्ति? श्रवणं विस्मरणम् एककालेन भवेत् इति। समनन्तरं किमस्ति? श्रवणं विस्मरणम् एककाले करणीयानि। अविलम्बे भावमस्ति, तद् वाक्यभावमस्ति, श्रवणसमनन्तरं वाक्य पद प्रयोगं कथमस्ति? విన్నంతనే వినగానే వెంటనే అని ఒకటే కాలంలో వెంటనే మర్చిపోవాలి అని. अविलम्बं समनन्तरम् अर्थात् मध्ये विलम्बः नास्ति। यस्मिन् क्षणे श्रवणं तस्मिन् क्षणे विस्मरणम्। विना विलम्बं विस्मरणम् आवश्यकम् इति। समानं समनन्तरम् इति झटिति इति मन्ये। झटिति झटति अर्थमस्ति वा? झटति अर्थमस्ति वा?
एव तत्वा अविलम्बेन पदप्रयोगं अविलम्बं विलम्बम् विलम्बम् अकृत्वा यस्मिन् अवगतं महोदय, भावम् अवगतमस्ति महोदय, भावम् अवगतमस्ति महोदय, परन्तु तस्य पदप्रयोगं कथं कृतवन्तः इति अहं पृच्छामि। भवति भवति साहित्ये एवं भवति गमनसमनन्तरं यथा अनन्तरं समनन्तरं श्रवणसमनन्तरम् एव विस्मरणीयानि इति। अस्तु, नेक्स्ट् कः पठति? नागलक्ष्मी नागवाणी नाग नाम्ना अस्ति अत्र नाग। हाँ महोदय। रमणसकाशतः उपकृताः अपि न प्रति एवम् उक्तवन्तः अभवत्। केचित् ग्रामवृद्धाः रमणस्य धनगुप्तस्य च मध्ये प्रवृत्तं वृत्तान्तं श्रुतवन्तः। ते वेदिकायां रमणम् आहूय उपदिष्टवन्तः। वत्स, धनगुप्तः वाचाटः सदा कृत्सितानि वचनानि एव रटति। एतदर्थं भवान् मा चिन्तयतु। यदि शुनकः भषति तेन लोकस्य को वा लाभः का हानिः। का वा हानिः। हाँ, यदि शुनकः भवति तेन लोकस्य को वा लाभः का वा हानिः। अवगतम् अस्ति वा? केचित् भावं किमस्ति? रमणस्य धनगुप्तस्य च मध्ये प्रवृत्तं वृत्तान्तं श्रुतवन्तः। के श्रुतवन्तः? यदि किमपि वाक्यस्य अर्थं ग्राह्यं चेत् किं कर्तुम् आवश्यकं? प्रथमं क्रियापदं किमस्ति इति द्रष्टुम् आवश्यकम्। केचित् ग्रामवृद्धाः रमणस्य धनगुप्तस्य च मध्ये प्रवृत्तं वृत्तान्तं श्रुतवन्तः। क्रियापदं किमस्ति अत्र? वृत्तान्तं श्रुतवन्तः। क्रियापदमस्ति। तदनन्तरं किं कर्तुम् आवश्यकं? के श्रुतवन्तः। के श्रुतवन्तः। के श्रुतवन्तः? के श्रुतवन्तः? केचित् ग्रामवृद्धाः। केचित् ग्रामवृद्धाः श्रुतवन्तः। केचित् प्रयोगं किमस्ति? अनिश्चितार्थकप्रयोगमस्ति। अनिश्चित। एषः रामः, एषः सुरेशः, एषः तथैव नास्ति। केचित् ग्रामवृद्धाः, ग्रामे के वृद्धाः सन्ति ते कानिचित् केचित् ग्रामवृद्धाः रमणम् आहूतवन्तः खलु। रमणस्य धनगुप्तस्य मध्ये किम् अभवत् इति ते ज्ञातवन्तः। वृत्तान्तं श्रुतवन्तः। किम् अभवत्? किम् अभवत् इति वृत्तान्तं श्रुतवन्तः। तदनन्तरं किं कृतवन्तः? ते ग्रामवेदिका भवति खलु। न्यायवेदिका भवति। ग्रामवेदिका वृद्धाः भवन्ति, ज्ञानवृद्धाः भवन्ति। ते तिष्ट्वा ते न्यायनिर्णयं कुर्वन्ति खलु। ग्रामवेदिकायां रमणम् आहूय उपदिष्टवन्तः। उपदिष्टवन्तः अर्थात् किमस्ति?
उपदेशं कृतवन्तः। कृतवन्तः उपदेशं कृतवन्तः उपदिष्टवन्तः मीन्स् उपदेशं कृतवन्तः, सूचना दत्तवन्तः, सम्यक् अवगाहना कृतवन्तः। So ते ग्रामवेदिकायां रमणम् आहूय लपन्तमस्ति आहूय पिलिचि आह्वानं कृत्वा आहूय अर्थात् किमस्ति आह्वानं कृत्वा ते ग्रामवेदिकायां रमणम् आह्वानं कृत्वा उपदेशं कृतवन्तः। कथम् उपदेशं कृतवन्तः? हे वत्स धनगुप्तः वाचाटः किं? वाचाटः धनगुप्तः कीदृशः अस्ति उक्तवन्तः? वाचाटः अर्थं किम्? వాచాలహ వదరుబోతు अधिकं भाषयति। किम् आवश्यकं तत् सम्यक् न भाषयति, अधिकं भाषयति। वाचाटः अर्थं किमस्ति? बहुवाक्यम् वाक्यं करोति, सम्यक् किम् आवश्यकं भाषयति, अधिकं भाषयति। अधिकं भाषयति। सः धनगुप्तः वाचाटः अर्थात् किञ्चित् निन्दां कृतवन्तः धनगुप्तं। धनगुप्तः अधिकवान् वाचालं करोति इति उक्तवान्। सदा कुत्सितानि वचनानि रटति अर्थात् किम्? पुनः पुनः वदति। पुनः वदति चेत् रटनं भवति। रटनम् अर्थात् किम्? रटनम् अर्थात् पुनः पुनः पठनं, पुनः पुनः रिपीटिंग सदा मननं करोति। कथं रटनं कथं करोति? कानि करोति? वचनानि करोति। कीदृशानि वचनानि? कुत्सितानि वचनानि। कीदृशीनि वचनानि? मल्ली सदा किमस्ति? कुत्सितम् अर्थात् कुवाक्यं। कुत्सितवाक्यं कुवाक्यं खलु। कुत्सितपुरुषः कुपुरुषः, कुत्सितपुरुषः कुत्सितः वचनं कुवचनं, कुत्सितानि वचनानि एव रटनं करोति। कदा करोति? सदा करोति। धनगुप्तस्य सादृशः जनाः वाचाटः भवन्ति, कुत्सितानि वचनानि रटनं कुर्वन्ति। पुनः एतदर्थम् अर्थात् एतत् प्लस् अर्थम् एतदर्थं भवान् मा चिन्तयतु। एतदर्थं भवान् मा चिन्तनं मा करोतु। चिन्तनं न करोतु। स्थापयतु। विषये नीत्वा खेदं मा भवतु। खेदं न भवतु। यदि शुनकः भषति तेन लोकस्य को वा लाभः? शुनकः कः? शुनकः धनगुप्तः विषये शुनकः इति उक्तवन्तः। यदि शुनकः भवति, धनगुप्तः सादृशः शुनकः भवति, भषति, धनगुप्तः सादृशः शुनकः भषति, तेन लोकस्य को वा लाभः?
अस्माकं कृते किं लाभमस्ति? सः भाषते एव। सो धनगुप्तः भाषति, भाषणे भाषणं करणीयः। किमर्थं चिन्तयति? यदि शुनकः भाषति तेन धनगुप्तस्य सादृशः शुनकः भाषति तेन लोकस्य कोऽपि कः वा लाभः लाभः न भवति। न भवति, किमपि लाभः न भवति। किमर्थं स्वीकृत्य किमर्थं भवान् चिन्तयति? भवान् निन्दितवान् इति स्मरति, पुनः पुनः स्मरित्वा भवतः मति किमर्थं दोषं स्थापयति इति उक्तवन्तः। का वा हानिः इति सः तथैव उक्तवान् चेत् किं हानि भवति अस्माकं कृते? किमपि हानि न भवति खलु? न भवति, न भवति। तदर्थं चिन्ता मास्तु इति किञ्चित् तं किञ्चित् सा शान्ति प्राप्तुं सूचितवन्तः। महोदय, वाचाटः पदविवरणं करोतु महोदय। वाचाटः पदविवरणं के वचनं पुनः पुनः करोति सः वाचाटः। किमपि वाक्यं पुनः पुनः तथैव सम्यक् न वदति। यदा वाक्यं वक्तुम् आवश्यकं तदा न वदति। अति मेधारूपेण वाक्यानि वदन्ति। प्रतिवाक्यं विपरीतार्थं स्वीकुर्वन्ति। तथैव वाचाटः वाक्यानि वदन्ति, ते वाचाटः भवन्ति। महोदय, मम अभिप्रायः यः अनावश्यकवचनानि वदति, अनावश्यकवचनानि रटति पुनः पुनः वदति, पुनः पुनः वदति, सः एव वाचाटः। वाचालः अपि तेलुगु भाषणे वाचालः वदति। वाचालः अपि वक्तुं शक्यते। वाचालः वाचाटः चाटः वाचाटः वाचालः एकमेव। चाटनं करोति, अधिकचाटनं करोति वाचाटः। रटनं करोति अर्थात् पुनः पुनः वदति। रटनं वाचाटः, वाचाटनं वाचाटनं Mahodaya, Vachataha means who gossips indiscreet. Who gossips indiscreet. अर्थात् संस्कृतरूपेण कथं indiscreet अर्थात् किमपि भावं न भवति, किमपि सम्यक् अवगाहनं न भवति, किमपि उपयोगं न भवति, तथैव वाक्यानि वदति चेत् वाचाटः भवति। यः अनावश्यकपदानि पुनः पुनः अनावश्यकपदानि अनावश्यकरूपेण चिन्तयति, सम्यक् न चिन्तयति, कुत्सितरूपेण चिन्तयति, कुत्सितरूपेण वाक्यानि वदति, सः वाचाटः। किम् आवश्यकं तत् सम्यक् किम् आवश्यकं तत् वाक्यं न वदति। एतदर्थं भवान् मा चिन्तयतु, भवान् मा मनसि चिन्तनं मा करोतु, दुःखितः मा भवतु, दुःखितः मा भवतु। Sanskrit jalpakah. वाचाटः अर्थात् जलपाकः। किमपि सारं नास्ति। जलपाकः वाचाटः तानि वाक्यानि किमपि सम्यक् सारं न भवति, किमपि विषयं न भवति, किमपि वदति। నోటికి ఏదొస్తే అది వాగేశాడు అంటాం కదా. సందర్భం లేకుండా ఇష్టం వచ్చింది ఉద్దేశం లేకుండా, కిమపి భావం సరిగ్గా లేకుండా వాడి ఇష్టం అడిగారు.
ఇప్పుడు ఆ తర్వాత పదంలో ఉన్నది కదా, కుక్షితాని వచనాన్ని రటంతి అట్లాంటి వాళ్ళే వాచాటకులు అన్నట్టు కదా. అది కూడా చెప్పేశాడు అక్కడ, అదే ఇచ్చాడు అక్కడ. వాచాటకు అర్థం ఇచ్చాడు కరెక్ట్. భవాన్ సమ్యక్ ఉక్తవాన్. వాచాట అర్థాత్ అత్ర దత్తవంతः. సదా కుత్సితాని వచనాని యః కుత్సితాని వచనాని సదా రటతి సహ వాచాట. యః కుత్సితాని వచనాని సదా రటతి సహ వాచటः. अत्र इतोपि दत्तवन्तः। शुनकः भषति तेन लोकस्य को वा लाभः का वा हानिः सः वाचाटः। न लाभः न हानिः। वाचाटनं कृते किमपि लाभः न भवति, किमपि हानिः न भवति, सारः न भवति, किमपि सारः नास्ति तत्र। तो अग्रे गच्छामः। वसुंधरा माता, वसुंधरा जी। सर्वेषां नमस्कारं बहु। सर्वेषां समानाभिप्रायं श्रुत्वा ज्ञात्वा एकं सर्वेषां समानाभिप्रायं श्रुत्वा ज्ञात्वा धनगुप्तस्य विषये रमणः स्वयं चिन्तितवान्। धनगुप्तः महान् धनिकः, ग्रामीणानां तेन सह सम्बन्धः अस्ति एव, अतः एव तस्मै उपदेशं कर्तुं सर्वे भीताः। किन्तु धनगुप्तस्य विषये प्रतिकारः करणीयः एव इति। किमर्थमस्ति अत्र? सर्वेषां समानाभिप्रायं ज्ञात्वा धनगुप्तस्य विषये रमणः स्वयं चिन्तितवान्। किं कृतवान् रमणः? अत्र क्रियापदं किमस्ति? चिन्तितवान्। कः चिन्तितवान्? सर्वेषां कः चिन्तितवान्? चिन्तितवान् कः? रमणः चिन्तितवान्। रमणः किं चिन्तितवान्? कस्य विषये चिन्तितवान्? अभिप्रायं धनगुप्तस्य विषये चिन्तितवान्। धनगुप्तस्य विषये चिन्तितवान्। धनगुप्तः विषयं नीत्वा धनगुप्तः किमर्थं तथैव वदति इति विषयं चिन्तितवान्। कदा चिन्तितवान्? ज्ञात्वा। कदा चिन्तितवान्? ज्ञात्वा। किं ज्ञात्वा चिन्तितवान्? अभिप्रायं, समानाभिप्रायं। केषाम् अभिप्रायं? सर्वेषां जनाः, ग्रामवृद्धाः, ग्रामवृद्धाः जनाः, मित्राणां समानाभिप्रायं ज्ञात्वा, मित्राणां ग्रामवृद्धानां समानाभिप्रायं ज्ञात्वा धनगुप्तस्य विषये चिन्तित्वा रमणः स्वयं मनसि चिन्तितवान्। स्वयं मनसि अर्थात् स्वयमेव तस्य मनसि एव चिन्तितवान्। किं चिन्तितवान्? धनगुप्तः महान् धनिकः, अधिकः धनम्, धनम् अस्ति, तस्य समीपे अधिकं धनम् अस्ति, सः महान् धनिकः खलु। धनगुप्तः महान् धनिकः। ग्रामीणां तेन सह सम्बन्धः अस्ति एव। सम्बन्धं किमर्थं सम्बन्धम् अस्ति? धनमस्ति खलु, सर्वेषां कृते धनम् आवश्यकं। धनम् आवश्यकं, तत् कारणात्
तस्य समीपं समीपे गच्छन्ति, गच्छन्ति समयं गच्छन्ति, धनं स्वीकुर्वन्ति, कारणात् तत्कारणात् चेत् किमपि वक्तुं न शक्नोति। धनगुप्तस्य विषये किमपि वक्तुं न शक्नोति। अतः एव अतः एव तस्मै उपदेशं कस्मै धनगुप्तया उपदेशं धनगुप्तया उपदेशं कर्तुं न शक्नोति। सर्वे धनगुप्तस्य भीताः समीपे अधिकं धनम् अस्ति, अधिकं धनमस्ति, किमपि स्वस्तनदिने किमपि आवश्यकं भविष्यति, आवश्यकं भवति चेत् इदानीं निन्दां करोति चेत् श्वः पुनः धनं न मिलति, इति भीतिः भवति खलु। तत्कारणात् किमपि वक्तुं न शक्नुवन्ति। धनगुप्तस्य उपदेशं किञ्चित् वाक्यं कर्तुं भीताः। अस्तु, किन्तु धनगुप्तस्य विषये परन्तु रमणः किं चिन्तयति? करणीयः एव इति। रमणः युवकः, प्रतीकारवाञ्छा अस्ति। प्रतीकारवाञ्छा कृते किं कुर्वन्ति, किं कर्तुम् इच्छन्ति? प्रतीकारं कर्तुम् आवश्यकं, तस्य गुणपाठं दातुम् आवश्यकम् इति चिन्तयति। किन्तु धनगुप्तस्य विषये प्रतीकारः करणीयः इति चिन्तयति एव इति चिन्तयति। रमणः चिन्तयति। अस्तु, लक्ष्मीजी, एस् लक्ष्मीजी, एस् लक्ष्मी। नमो नमः। नमो नमः। एकदा न दृश्यते। एकदा सुदूरतः ग्रामतः कश्चिन् मल्लः परोपकारिणः रमणस्य गृहम् आगतवान्। उक्तवान् च, अहं मल्लविद्या निपुणः। एकस्मिन् ग्रामे एतस्मिन् ग्रामे मल्लविद्यां प्रदर्श्य ग्रामीणान् संतोषयामि। ग्रामीणाः आहत्य 100 दिनारान् ददतु, तेन बहु सन्तुष्टः भविष्यामि। कृपया एतदर्थं साहाय्यं करोतु। पुनः, एकदा सुदूरतः ग्रामतः कश्चित् मल्लः परोपकारिणः रावणस्य गृहम् आगतवान्। अत्र पश्यतु, कः आगतवान्? मल्लविद्या निपुणः। उक्तवान् च, अहं मल्लविद्या निपुणः। मल्लविद्या निपुणः आगतवान्। कुत्र आगतवान्? कः आगतवान्? रमणस्य गृहम् आगतवान्। लक्ष्मीजी, आगतवान् खलु, कः आगतवान्? मल्लविद्या निपुणः अर्थात् किम्? यः मल्लविद्यायां निपुणः सः मल्लयुद्धविशारदः निपुणः। मल्लविद्यायां निपुणः, मल्लविद्यायाम् अधिकं जानाति, सः मल्लविद्या निपुणः। सप्तमी तत्पुरुष। सप्तमी आगतवान्। मल्लविद्या निपुणः आगतवान्। कुत्र आगतवान्? रमणस्य गृहम् आगतवान्। रमणस्य गृहम् आगतवान्। रमणस्य गृहं कः आगतवान्? मल्लविद्या निपुणः आगतवान्।
मल्लविद्यानिपुणः आगतवान् रमणस्य गृहं मल्लविद्यानिपुणः आगतवान् आगत्य किं कृतवान् किम् उक्तवान् एकवारं रमणः कीदृशः अस्ति परोपकारिणः अस्ति रमणः परोपकारी रमणः परोपकारिणः रमणस्य गृहम् आगतवान् कुतः आगतवान् सुदूरतः ग्रामतः कुतः आगतवान् सुदूरतः ग्रामतः आगतवान् कश्चित् मल्लः अत्र अस्ति मल्लविद्यानिपुणः कश्चित् मल्लः अर्थात् किमस्ति नामं न जानीमः किमपि नामं वगैरह न जानीमः अनिश्चितमल्लः किमपि विषयान् वयं न जानीमः कोऽपि मल्लः आगतवान् कोऽपि मल्लः कश्चित् मल्लः आगतवान् कुत्र आगतवान् रमणस्य गृहम् आगतवान् रमणः कीदृशः अस्ति परोपकारिणः अस्ति परोपकारी अस्ति आगत्य किं कृतवान् उक्तवान् मल्लः रमणस्य गृहम् आगतवान् तदनन्तरं किं कृतवान् उक्तवान् किम् उक्तवान् प्रदर्शनं कर्तुम् उक्तवान् अहं मल्लविद्यानिपुणः अर्थात् अहं मल्लविद्यायां निष्णातः अहं मल्लविद्यां कर्तुं शक्नोमि अहं मल्लविद्या प्रदर्शनं कृत्वा धनसम्पादनं करोमि इति उक्तवान् मल्लविद्यानिपुणः एतस्मिन् ग्रामे अर्थात् ग्रामः शब्दस्य सप्तमी प्रयोगं ग्रामे सः एषः ग्रामः एतस्मिन् ग्रामे एषः ग्रामः प्रथमा विभक्ति एतस्मिन् ग्रामे एतस्मिन् ग्रामे मल्लविद्यां प्रदर्शय आगतवान् प्रदर्श्य किमस्ति प्रदर्शनं कृत्वा अर्थात् किमस्ति प्रदर्शनं कृत्वा किं प्रदर्शनं कृत्वा मल्लविद्या श्रीलिङ्गशब्दमस्ति तां प्रदर्शनं कृत्वा मल्लविद्यां प्रदर्शनं कृत्वा किं करोमि संतोषयामि कान् संतोषयामि कान् ग्रामीणान् संतोषयामि तो पुनः वदतु किम् उक्तवान् मल्लविद्यानिपुणः किम् उक्तवान् सा उक्तवान् मल्लविद्या प्रदर्शय ग्रामीणान् संतोषयामि इति उक्तवान् अनन्तरं किम् उक्तवान् अनन्तरं ग्रामीणाः आहत्य 100 दिनारान् ददतु इति इतोपि किम् उक्तवान् भवान् ग्रामीणाः आह्वानं करोतु आहत्य मीन्स् अर्थं किमस्ति आह्वानं कृत्वा आहत्य अर्थं किमस्ति आह्वानं कृत्वा सो ग्रामीणाः आह्वानं कृत्वा महोदय तत्र आहत्य टोटल आहत्य मीन्स् आह्वानं कृत्वा खलु न मम अभिप्रायः ग्रामीणाः सर्वे मिलित्वा आहत्य आह्वानम् इति लब् प्रत्ययम् आहूय भवति खलु आहत्य मीन्स् सङ्ग्रहणं कृत्वा आम् सङ्ग्रहणं कृत्वा सर्वे मिलित्वा मां 100 दीनारान् ददतु
आहत्य संग्रहणं कृत्वा ग्रामीणा आहत्य ग्रामीणुల దగ్గర నుంచి అని ग्रामीणाः सर्वे मिलित्वा ग्रामीणाः सर्वे मिलित्वा मां 100 दीनारां ददातु ददतु 100 दीनारां ददतु ददतु अर्थात् एकग्रामीणः न दातुं न शक्यते खलु सर्वेषां धनं स्वीकृत्य ददातु इति सो परोपकारी खलु सः एतत् कार्यं सम्यक् करोति तत्कारणात् पृष्टवान् अस्तु कः भवति नागलक्ष्मी तो वदतु महोदय तेन अग्रे गच्छतु हलो हरि ओम् अग्रे तेन बहु सन्तुष्टः भविष्यामि तो पुनः वदतु कः उक्तवान् मल्लविद्यानिपुणः किम् उक्तवान् मल्लः कश्चित् मल्लः आगतवान् खलु कश्चित् मल्लः किम् उक्तवान् मल्लः किम् उक्तवान् अहं मल्लविद्यानिपुणः पठतु अहं मल्लविद्यानिपुणः मह्यं मल्लविद्याप्रदर्शनं कर्तुम् इच्छामि इच्छामि 100 दिनारान् ददतु तेन बहु सन्तुष्टं भविष्यामि इति उक्तवान् मां 100 धनाराम् आवश्यकम् यदि 100 दीनारां दास्यति चेत् अहम् अत्र ग्रामे मल्लविद्याप्रदर्शनं करोमि इति उक्तवान् माम् एतत् साहाय्यं करोतु इति उक्तवान् कृपया एतादृशः साहाय्यं करोतु इति उक्तवान् खलु महोदय अन्ते न दृश्यते एकद्वे वाक्यद्वयम् अस्ति खलु तेन बहु पर्यन्तमेव इदानीं सम्यक् मास्तु न किञ्चित् उपरि धन्यवादः महोदय कृपया करोतु अत्र अस्ति सो अत्र स्थापयामः अग्रे गच्छामः किमपि अग्रे गच्छामः महोदय एकः सन्देहः एतस्मिन् ग्रामे सतिसप्तमी मल्लविद्याप्रदर्शनं ग्रामीणान् कादु कुत्र थर्ड सेंटेन्स एतस्मिन् ग्रामे मल्लविद्यायां प्रदर्श ग्रामीणान् सन्तोषयामि అది సత్సప్తమి ఎలా అవుతుంది సత్సప్తమి అర్థాత్ కిం శారదాజీ సత్సప్తమి అంటే కనుక రెండు క్రియాపదాలే రెండు క్రియలు ఉండాలి కదా రెండు ఇది క్రియాపదాలు కాదు కాదు కరెక్ట్ రెండు సుబంతాలు ఇవి ఒకేసారి జరగాలి అది సత్సప్తమి ప్రయోగం కదా శారదాజీ द्वे कार्ये एकं समये कर्तुम् इच्छति समयकारणनिष्पत्ति एतत् कार्यं भवति तत्समये अन्यकार्यमपि भवति आं महोदय क्षम्यतां प्रयोगम् उपयोगं करोतु अवश्यं तत्समये यदि कोऽपि क्रियापदं नीत्वा तं क्रियापदस्य सप्तमी प्रयोगं कृत्वा तत्र क्रियापदस्य कर्ता कः अस्ति तमपि सप्तमी रूपेण वदति चेत् सत्सप्तमी प्रयोगं वदामः अवगतमस्ति खलु आं महोदय तो अत्र तथैव द्वे कार्ये नास्तः एकस्मिन् ग्रामे अस्ति एकस्मिन् ग्रामे किमपि कार्यं भवति तो अत्र सप्तमी प्रयोगमेव सत्सप्तमी प्रयोगं नास्ति अग्रे कः पठति मल्लेश महोदय
पठितुं शक्नोति वा? धनगुप्तस्य कृते नमस्कारः महोदय। मल्लेशं पठति वा? नमस्कारः महोदय। మహోదయ కొంచెం నెట్వర్క్ తక్కువ ఉంది ఇక్కడ. अस्तु, पठितुं न शक्नोति वा? शास्त्री महोदय, बीजेके शास्त्री महोदय, बीजेके शास्त्री पठितुं शक्नोति वा? प्रभा दुर्गा महोदय पठितुं शक्नोति? प्रयत्नं करोतु। कः चिन्तितवान्? चिन्तितवान् चिन्तितवान् क्रियापदमस्ति। कः चिन्तितवान्? कः चिन्तितवान्? रमणः चिन्तितवान्। कः चिन्तितवान्? रमणः चिन्तितवान्। किं चिन्तितवान्? प्रतीकारं कर्तुम् एषः समयः इति चिन्तितवान्। कस्य प्रतीकारं कर्तुं? कस्य प्रतीकारं कर्तुं? कस्य? धनगुप्तस्य। धनगुप्तस्य कृते। धनगुप्तस्य कृते प्रतीकारं कर्तुं एषः एव। एषः एव अर्थात् इदे, दिस् ओन्ली एव अर्थात् ओन्ली। एषः एव समुचितं समयः। किमस्ति? समयः अस्ति। कीदृशः समयमस्ति? समुचितः समयः। समुचितः समयः इति कः चिन्तितम्? कस्य प्रतीकारं कर्तुम् आवश्यकम्? अग्रे मल्लं उक्तवान् च, चिन्तितवान् च, उक्तवान् च। प्रथमं चिन्तितवान्, द्वितीयं किं कृतवान्? उक्तवान्। मल्लं प्रति उक्तवान् च। किम् उक्तवान्? अस्ति। अस्ति क्रियापदमस्ति। कः अस्ति? कः अस्ति? धनिकः अस्ति। धनिकः अस्ति। कः अस्ति? धनिकः अस्ति। महान् धनिकः अस्ति। कीदृशः धनिकः? महान् धनिकः। तस्य नाम किम्? धनगुप्तः। कुत्र अस्ति धनगुप्तः? एतस्मिन् ग्रामे। एतस्मिन् ग्रामे विभक्ति किमस्ति? सप्तमी विभक्ति। उत्तमम् उत्तमम्। तदनन्तरं वदतु। सः आद्रियते। आद्रियते अर्थात् किम्? आदरणं करोति। आदरणं करोति, आद्रियते। सः आद्रियते। सः कः? धनगुप्तः आद्रियते। धनगुप्तः किम् आद्रियते? कामाद्रियते? मल्लविद्याम् आद्रियते। मल्लविद्याम् आदरणं कुर्यते। तस्य प्रार्थनां करोतु। तस्य समीपं गत्वा प्रार्थनां करोतु। प्रार्थनां करोतु।
సత్యనారాయణమూర్తి గారు మ్యూట్ చేయండి. మీ ఇంట్లో విషయాల్ని మాకు తెలిసిపోతున్నాయి. అంత కోపం పనికిరాదు సార్, అంత కోపం పనికిరాదు సార్. ఓకే. किं करोतु प्रार्थना कः कर्तुम् आवश्यकं, कः प्रार्थना कर्तुम् आवश्यकं? मल्लः प्रार्थना कर्तुम् आवश्यकं. कस्य प्रार्थना? धनगुप्तं प्रार्थना कर्तुम् आवश्यकं खलु. तस्य समीपं सः अवश्यं करिष्यति एव చేస్తాడు. he will do it. करोति एव करिष्यति एव करिष्यति एव. किं करिष्यति एव? सहायं कः करिष्यति एव? धनगुप्तः करिष्यति. अस्तु, नेक्स्ट. अत्र टाइम అయిపోయింది సార్. మహోదయ ఆద్రియతే ఇత్యుక్తే మహోదయ ఆద్రియతే ఇత్యుక్తే ఆదరణం కరోతి. ఆదరణం కరోతి. ఆద్రియతే. ఓకే. అస్తు ఆద్రియతే మీన్స్ ఆదరణం కరోతి. ఆదరణం కరోతి. అస్తు మహోదయ. अस्तु. अत्र अत्र स्थापयामः, अग्रे गच्छामः. मल्ल अति इतोपि नर्मदाजी अग्रे पठतु. मल्लः. महोदय नमस्कारः. महोदय नमस्कारः. मल्लः धनगुप्तस्य गृहं गत्वा धनगुप्तं प्रार्थितवान्. महाशय, अहं मल्लः. मल्लविद्यायां भवतः अतीव आदरम् इति श्रुतवान्. मम मल्लविद्या प्रदर्शनार्थं कृपया व्यवस्थां करोतु. पारितोषिकरूपेण 100 दीनाराः यदि दीयन्ते अहं बहु सन्तुष्टः भवामि इति. कः उक्तवान् एतानि वाक्यानि? एतानि वाक्यानि मल्लः उक्तवान्. कम् उक्तवान्? धनगुप्तः धनगुप्तम् उक्तवान्. कीदृशम् उक्तवान्? प्रार्थितवान्. मल्लं धनगुप्तस्य गृहं गत्वा, कुत्र गत्वा? धनगुप्तस्य गृहं गत्वा. कः धनगुप्तस्य गृहं गत्वा उक्तवान्? कः? मल्लः. पुनः वदतु, किम् उक्तवान्? किम् उक्तवान् महोदय? ఒకసారి ప్రశ్న అడగరా? किम् उक्तवान्? मल्लः किम् उक्तवान्? धनगुप्तस्य गृहं गत्वा मल्लः किम् उक्तवान्? अहं मल्लः मल्लविद्यायां भवतः अतीव आदरम् इति श्रुतवान्. अर्थात् किमस्ति? आदरम् इति श्रुतवान्. धनगुप्तमहोदय, हे धनगुप्तमहोदय, भवान् महान् पुरुषः. भवान् मल्लविद्याम् इच्छन्ति, मल्लविद्या कृते बहु आदरं कुर्वन्ति इति अहं श्रुतवान्. मल्लविद्यायां भवतः अतीव आदरः इति श्रुतवान्. अर्थात् किमस्ति? हे महोदय, भवान् महान् पुरुषः. भवान् मल्लविद्या कृते अधिकम् इच्छा अस्ति. तो भवान् मल्लविद्याम् आदरं करोति. मल्लविद्या निपुणानां कृते किमपि साहाय्यं करोति इति अहं श्रुतवान्. तथैव तस्य प्रशंसां कृतवान्. महोदय
ఒక్క నిమిషం ఉండండి. శ్రూయతే. ఒక్క నిమిషం ఉండండి. ఒక్క నిమిషం, జస్ట్ 1 minute. హరి ఓం, హరి ఓం, హరి ఓం. చెప్పండి. హలో, నమస్కారం, చెప్పండి. మీకు వచ్చేసిందా లేకపోతే మీరు చేశారా? నేను చేయలే, మీరే చేశారు. నేను ఎలా ఉన్నారు? మీరు ఎలా ఉన్నారు? మీరు ఎలా ఉన్నారు? నేను ఏంటంటే వీడియో కాలే పెడతానండి. అది ఇబ్బంది పెట్టినట్టున్నాను. క్లాస్ లో ఉన్నాను, సంస్కృత క్లాస్ లో ఉన్నాను. తర్వాత కొంచెం అయిపోయిన తర్వాత చేయండి అన్న. అలాగే అలాగే చేస్తాను. అలాగే అలాగే, నమస్కారం. నేను ఏం లేదు, సత్యనారాయణ గారిని ఒక ఆయన ఫోన్ చేయమన్నాను మీకు. శ్యామూర్తి గారు, సత్యనారాయణ గారు. हरि ओम। महोदय अस्मि, अहम अत्रैव अस्मि। రాజు మహోదయ ఫోన్. అచ్చా, రాజు గారు కాల్ చేశారా? ఓకే ఓకే, బాగున్నారు కదా? ఓకే. కొత్త వదతు నర్మదాజీ. మహోదయ किम् उक्तवान् गुप्तमहाशय? अहं मल्लः स्वीयवाक्यान् वदतु। भवानपि मल्लविद्यायां निपुणः। मम मल्लविद्या प्रदर्शनार्थं कृपया व्यवस्थां करोतु। व्यवस्थां मीन्स् अरेंजमेंट्स् महोदय। व्यवस्था मीन्स् अरेंजमेंट्स्। पारितोषिकं रूपेण 100 दीनाराः ददातु। अहं बहु सन्तुष्टः भवामि इति मल्लः उक्तवान्। अस्तु, अत्र स्थापयामः। अग्रे सर वन सेंटेंस सर। अहं मल्लयुद्ध प्रदर्शनं चिकीर्षुः। करेक्ट है ना सेंटेंस फॉर्मेशन? मल्लयुद्ध प्रदर्शनं कर्तुमिच्छामि चिकीर्षुः। करेक्ट, सम्यक् अस्ति। इतोपि कोऽपि वक्तुमिच्छन्ति वा? हरि ओम्। ఇంకెవరైనా మాట్లాడాలనుకుంటున్నారా? ఎనీబడి వాంట్స్ టు స్పీక్? नास्ति चेत् क्षम्यतां महोदय, क्षम्यतां महोदय, अहं अलमस्ति। रत्नं चलरत्नं। नमस्ते महोदय। नमस्ते नमस्ते महोदय। नमस्ते नमस्ते, वदतु। आचार्य वदतु महोदये। आचार्य नमस्ते। किमपि वक्तुम् इच्छति वा? अहम् अन्य कारणात् ఏమాడుకున్నారు మీరు? చతుర్థవాదనే ఇదానీం చెప్పండి, ఏం చెప్పాలనుకున్నారు? ఉపస్థితవతి. మీరేదో మీరు హరి ఓం. రత్నం గారు చెప్పండి, మాట్లాడండి, వదతు. అన్మ్యూట్ కృత్వా వదతు. హరి ఓం. రత్నం గారు
अस्तु तो स्थापयामः నమస్కారం గురుగారు, నేను ఒక ప్రశ్న అడగచ్చా? पृच्छतु పారితోషిక రూపేణ 100 దీనారాः यदि దీయంతే అహం బహు సంతుష్టः భవామి ఇతి. సంతుష్టः అన్నది తా ప్రత్యయం కదా సార్? తా ప్రత్యయం, సంతుష్టः తా ప్రత్యయం భవతి అత్ర. మరి కర్తరి వాక్యం సంతుష్టः భవామి కాబడి ఉంటాను. ఇక్కడ క్రియారూపంలో వాడలేదు, దీన్ని నామవాచక రూపంలో వాడాడు. యది దీయంతే అహం బహు సంతుష్టः భవామి. భవామి క్రియ, అహం భవామి వాక్యం. అంటే సంతుష్టः ఇక్కడ మరి తా ప్రత్యయం కింద రాదా? నామవాచక రూపం వస్తే కాబడి ఉంటాను, సంతుష్టము కాబడి, సంతోషము కాబడి ఉంటాను. సంతుష్టः అంటే ఇక్కడ అడ్జెక్టివ్ అవుతుంది కదా మహోదయ? అడ్జెక్టివ్ రూపంలో, యాడ్వర్బ్ రూపంలో ఉంది. యాడ్వర్బ్ కథం భవామి సంతుష్టः భవామి, యాడ్వర్బ్ రూపంలో ఉంది, క్రియా విశేషణం. ఓకే సార్. యది దీయంతే అహం బహు సంతుష్టः నామవాచకం కింద పరిగణించబడుతుందా సంతుష్టः అన్నది? నామవాచకం కింద పరిగణించబడుతుంది. ఇక్కడ నామవాచక రూపంలో పనిచేస్తుంది, ఇక్కడ క్రియారూపంలో పనిచేయట్లా. క్రియారూపంలో పనిచేస్తే ఇప్పుడు ఈ కర్మ ఈ చేసిన కర్మ ఎవడో వాడిని చెప్పాలి, మనం ఆ కర్మని చెప్పాలి, ఆ కర్తని చెప్పాలి. ఆ కర్త కర్మ చెప్పట్లేదు. సంతుష్టः అహం సంతుష్టः భవామి, అహం సంతుష్టः అస్మి, అహం అస్మి క్రియ అక్కడ. आचार्य कः पुस्तकः पठन्ति? चन्दमाम अत्र स्थापयामः खलु. चन्दमाम इंटरनेट माध्यमे चन्दमाम अस्ति. अच्छा, तो ग्रुप माध्यमे लिंक प्रेषितवान् खलु. तत् लिंक नोदयति चेत् इति आगच्छति. 84 ఇయర్ 84వ సంవత్సరంలో చూస్తే ఇది మొదటి ప్రథమ కథ మా కథ అస్తి. अस्तु अत्र स्थापयामः, प्रार्थनां कुर्मः. कः प्रार्थनां करोति? अस्तु, हरि ओम्. बाबू महोदय इति शेरिंग स्थापयामि. शेयर so stop here. Okay. इस्लाम और नेहरू इंदिरा की अजब सिया. उमा सुंदरी महोदय किमपि वक्तुम् इच्छति वा? उमा सुंदरी महोदय न महोदय. भवत्याः हस्तं दर्शयति. చదవడానికి పెట్టాను. నేను చూడలేదు, అది నాకు వెనక కనపడలేదు. ఓకే, క్షమ్యతాం. పఠితుం హస్తం ఉన్నాయి. आगामि सप्ताहे वदामः. अस्तु महोदय, धन्यवादः. अहं न दृष्टवान्, क्षम्यताम्. न महोदय. बाबू महोदय, काप्रे महोदय नमस्ते. चंद्रशेखर महोदय नमस्ते. ते गतवन्तः. अस्तु बाबू महोदय. ओके, शारद गाరు పాడతారు. शारद गाరు. स्वस्ति प्रजाभ्यां परिपालयन्तां न्यायेन मार्गेण महीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितो ब्रह्मणा सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधना सदना सन्तु जीवन्तु शरदां शतम्। सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। सर्वे जनाः सुखिनो भवन्तु। सर्वं श्रीकृष्णार्पणमस्तु। धन्यवादाः। एकविषयं वक्तुमिच्छामि। भवती ब्रह्मणम् उक्तवती। ब्रह्मणं ब्राह्मणम् अधिकव्यत्यासमस्ति। ओके सर। ब्राह्मणम् अर्थात् ब्रह्मज्ञानी। ओके। ब्रह्मणम् अर्थात् परमात्मा परब्रह्म। तो ब्रह्मणं न वक्तव्यं, ब्राह्मणम्। ओके सर। ब्राह्मणां वक्तव्यम्। अस्तु महोदय, क्षम्यताम्। तथैव भवती सम्यक् उक्तवती, परन्तु एकविषयं भवत्याः दृष्टि आकर्षितुम् इच्छामि, तत्कारणात् उक्तवान्। चिन्ता मा, किमपि अन्यथा मा भवतु, अन्यथा मा चिन्तयतु। न चिन्ता नास्ति महोदय, अहम् अवगतम् अस्मि। अस्तु, ओके। जनगणमन गायामः। सर्वेभ्यः कृष्ण गायन्तु। जनगणमन अधिनायक पंजाब सिंधु गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उज्ज्वल जलधि तरंगा तव शुभ नामे जागे तव शुभाशिष मागे गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे। जय हिंद, जय हिंद, जय श्री राम, जय श्री राम। नमस्कारः सर्वेभ्यः। नमस्कारः, धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय, नमस्कारः महोदय। धन्यवादः आगामि कक्षायां पुनः आगच्छन्तु। धन्यवादः।